ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। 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 सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सः गुरुवे सः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं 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 सः गुरुवे सः गुरुवे नमः।
సహ గురువే నమః. ఓం గ్రాం గ్రీం